ॐ त्रातारमिन्द्रमभिता रमिन्द्रं हवे हवे सुहवपुंशो रवीन्द्रम् हुवेनु शक्रं बुरुहोतमिन्द्रग्गः स्वस्ति नो मघवाद्धात्विन्द्रः सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकं हविषाय जाम तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोध्यरुषकं समानायुः प्रमोषीः वयकं सोमो व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि तमीशानञ्जगतस्थस्तुषस्पतिं धियं जिन्वमवासे होमहे वयम् पूषा नो यथा वेद सामधत्रिते रक्षिता पायुरदब्ध स्वस्तये ओ त्वन्नो अग्ने वरुणस्य विद्वां देवस्य हेडो वयासिषीष्ठाः यजिष्ठो वह्नितमस्सोऽशुचा नो विश्वाद्देशागं च प्रममध्यस्मत् असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्छसादयित्या नमो देवि निरृते तुभ्यमस्तु आनो नियुद्भिश्यतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व योऽयं पातः स्वस्तिभिः सदा नः